श्री संकटनाशन विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे
शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्ताय तेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्ताय तेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्ताय तेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्ताय तेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः।
नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्बो लये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्ताय तेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक अत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्बो लये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्ताय तेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक अत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्बो लये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्ताय तेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक अत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्बो लये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरः। इति श्री सङ्कटनाशन विष्णुस्तोत्रं सम्पूर्णम्।